నూట ఎనిమిది రూపాలలో మహాగణపతులు ఏకాక్షరగణపతిభజాభ్యయదం ఖలు భక్తశోక దావానైం వరకు అజ్ఞాన వ్యవాహం ఉత్సాహవర్దనమహం సుతమీశ్వరస్ रोडु महागणपति दन्तेक्षु दन्तेक्षुबाणैः समं बिभ्राणो मणिकुम्भशालिकनिशं पासञ्च वक्त्राञ्चितं गौरङ्ग्या रुचिरारविन्दयुतया देव्या सनादान्तिकः सोणाङ्गः भवताम् नित्यं गणेशो महान् बालगणपति करस्तकदलीचूतपनसेक्षु कपित्थकं बालसूर्यप्रभं देवं वन्दे बालगणाधिपं तरुणगणपति फलं तिलां चेक्षुमपि हसैहि, ఫలం తిలం చేక్షు మినవస వహసై దత్తే సదాయరుణాంబాయుష్మాోగణ తరుణగపతి పాశాంకు పూస కపిత్బూ ఫలం తిలాం చేక్షు మపినవసై

अभयं च वरदं हस्तैर्ददानमूषकध्वजं बुद्धिगणपति त्रयीमयाखिलं बुद्धिदात्रे बुद्धिप्रदीपाय सुराधिपाय नित्याय सच्चाय नित्यबुद्धे नित्यं निरीहाय नमोऽस्तु नित्यं लक्ष्मीगणपति विभ्राणस्सु कबीजपूरकमलम्

సతితం సతతి శరణం భవదే సంతతి సుదృఢాంకూరు భవిష్యతి పుత్రమత్కూ గణనాయక సంతనలక్ష్మీ గణపతి శరణం సంతతిం భవిష్యంతి భవదే సంతతి సుదృఢాంకూరు భవిష్యతి దుర్గా గణపతి

विरिविरिगणपति सुसिद्धादं भक्तिजनस्य मामिहा मामिहासौख्यदन्तम् अकामिकाङ्गं भवबन्धहारं गजाननं भक्तियुतं भजा मा लक्ष्मीगणपति दन्तं कल्पलतापासरत्नकुम्भोपशोभितं बन्धुकमनीयङ्गं जयेत् क्षिप्रविनायकं हेरम्बगणपति अभयवरदहस्तः पासदन्ताक्षमालः परशुमधत्रिशीर्णं परशुमधत्रिशीर्षं मुत्करं मोदकं च विदधतु नरसिंहः पञ्चमातङ्गवक्त्रः कनकरुचिरवर्णः पातु हेरम्बनाम निधिगणपति विचित् रत्नैः कचितं सुवर्ण सम्भूतकङ्गुह्यमया प्रदत्तम् ददाङ्गुलीष्पाङ्गुलिकङ्गणेशा चित्तेन संशोभय तत्परे च स्वर्णवर्णचतुर्बाहुं पाशाङ्कुशधरं विभुम्

लीलाब्जं दाडिमं वीणाशालीकुञ्जाक्षसूत्रकं दददुच्चिष्टनामायं गणेशपातु मेचकः हरिद्रा गणपति हरिद्रापं चतुर्बाहुं हरिद्रावदनं प्रभुं पाशाङ्कुशदरं देवं मोदकं दन्तमेव च भक्ताभयप्रदातां वन्दे विघ्नविनाशनं मोदकगणपति नादबिन्दुकलात्मकं वरनारदादिसुपूजितं मोदकफलदायकं प्रमोदवदनविनायकं विनायकं मेधागणपति सकलभाग्यवंशकरं वरसाधुसज्जनसंहितम् अखिलदेवप्रदायकं मम आत्मरक्षकविनायकं मोह मोहनगणपति रक्ष रक्ष गणाध्यक्ष रक्ष रक्षक रक्षका भक्तानाम् अभयङ्त्राता भव भवान्नवान् भक्तानाम् अभयं कर्ता त्राता भव भवान्नवान् त्रैलोक्यमोहनगणपति कदा पीजापुरे धनुशूलचक्रे सरोजत्रुले पासा करै सन्दधानम्

यं पुस्तकाक्षगुणदण्डकमण्डलश्रीविद्योतमानकरभूषणमिन्दुवर्णं स्तम्भेरमाननचतुष्टयशोभमानं त्वां यः स्मरे द्विजगणाधिपते स धन्यः ऋणविमोचनगणपति सृष्ट्या ब्रह्मण सम्यक् पूजितः फलसिद्धये पार्वती सद तुमे मे संकहर प्रणम्य सरसा देंव गौरीपुत्र विनायक भद्रवा संस्में आयुष्का सिद्धे गुरुगणपति प्रवरम सर्वेवा सिद्धा योगिना सर्वस्वरूपं सर्वस्व స్వరూపిణం శిస్వపిణీం అవ్యక్తమక్షరం సత్యమాత్మస్వపిణీం వాయుతుల్య నిర్లిప్తాక్షికం స్వర్ణగణపతి వందే వందారు మందారమిభూషణనందనం అమందోహురం सिन्धुराननम् अर्कगणपति मूषारूढं लम्बसूत्रं सर्पयज्ञोपवीतिनल विषाणं पाशकमलं मोदकञ्च करैधृतं कुक्षिगणपति सरोजन्मनभूषाणां भरणोज्ज्वलहस्ततन्व्यासमा కుక్షి గణపతి సుక్షిగణపతి సరోజన్మనభూషాణం భరణోజ్వలహస్త తన్వ్యాసమాితరీంద్రం చంద్రచూడం త్రినేత్రం రక్తకాంతిం భజేత్తం ముప్పై రెండు పుష్టి గణపతి ఏకదంతం మహాకాయన్ లంబోతరంగజానం విఘ్న నాశకర దేరంభం ప్రణమామ్యహం ముప్పూడు వామనగణపతిబోదరం మహావీర్ నాగయజ్ఞోపశోతం అర్ధచంద్రతరం దేవం విఘ్న వ్యూహం వినాశనం యోగ యోగగణపతిగరుడో యోగ పట్టుాభిరామో బాలార్కబేంద్రనీలాంశు కార్జ పాక్షాన్ యోగదండం దో

दूर्वाङ्कुरान्वयै मनसा प्रदत्तां त्रिपञ्चपत्रैर्युतकाञ्च स्निग्धान् गृहाण विघ्नेश्वरसङ्ख्यया त्वं हीनाञ्च सर्वोपरिवक्रतुण्डा अभीष्टवरदगणपति नमस्ते वेदविदुषे नमस्ते वेदकारिणे कमन्यं चरणं यामः को नु नः

सुमनसः वागीसाध्यः सुमनसः सर्वार्थानामपक्षमे यं नत्वा कृतकृत्यां स्युः तं नमामि गजाननं यं नत्वा कृतकृत्या स्युः तं नमामि गजाननं सम्पत् गणपतिः पक्वचूतफलपुष्पा मञ्जरी चक्षुदण्डा तिलमोदकैः सह उध्वहन् परशुमन्तु ते नमः श्रीसमृद्धि यत हेमपिङ्गलः सूर्यगणपति हिरण्यगर्भं जगदेशितारं वृष्टिं पुराणं मण्डलस्तं गजाननं यं प्रविशन्ति सन्तस्तत्कालयोगैस्तमहं प्रपचे विजयगणपति

देवादिदेव नमस्ते प्रभोभक्तसंरक्षकाय नीलकण्ठगणपति विनायकं नायकमौक्तिकं त्रैह रावले रावळितं भुजङ्गमैः पिनाकिजन्नाकिजनेज्यमं नाकिजनेज्य पिना मं हासां पिनाकिजं नाकिजनेज्य हसां निवारणं वारण्वक्त्रमाश्रये

भ्राणमत्यद्भुतचित्ररूपं यपूजयत्तस्य समस्तसिद्धिः एकदन्तगणपति अगजाननपद्मार्गं गजाननमहन्निशम् अनेकदन्तं भक्तानाम् एकदन्तमुपास्मये विकटगणपति विकटो नाम विख्यातः कामा कामासुरविदाहकः मयूरवाहनच्छायं सौरब्रह्मधरः

బ్రహ్మే జగన్మంగళకం బ్రహ్మేజన్మంగళకం కృష్ణపతి శుండా విభూషార్థమనంతకేవర్ణజంకంచుక మా గ్రహేణు మా గృహేణం సువర్ణజకంచుక మగృహేణ మా గృహేణ్ణ రత్నై యుక్తం మనసామయాయ దత్తం ప్రభో త लं कुरुष्व कुबेरगणपति रत्नैः सुवर्णेन कृतानि गृहाण चत्वारि मया प्रकल्प्य सम्भूषयत्वं कटकानि नादा चतुर्भुजेषु व्याजविघ्नहारिन् रत्नगर्भगणपति हेरम्भते रत्नसुवर्णयुक्ते सुनूपुरमञ्जीरके तदैव

सुरासुरेन्द्रे सिद्धेन्द्र स्तुत्तम स्तौमि परात्परम् सुरासुरेन्द्रे हि सिद्धेद्ये हि स्तुत्तम परात्परम् सुरपद्मचिने संच गणेशं मंगलाय नमम् भक्त गणपति नारी केलाम्र कदली गुड़पाय सुधारिणम् सरस्य सांक सदृशं भजे भक्त गणाधिपम् విఘ్నగణపతి పాచాంకర పలాసి చాకవాహన విఘ్నం నిహస్ సర్వరక్వనో వినాయక కల్హారి కల్హారిశాళి కనిసక్షుస కల్హారిశాణిసక్షుకచాపబాణ దంత ప్రో కబర కనకజ్జ్వలాంగ

सर्वविघ्नविवर्जितं सर्वसिद्धिप्रदातारं वन्दे हङ्गणनायकं क्षिप्रसादगणपति यक्षकिन्नरगन्धर्वसिन्धविद् सिद्धविद्याधरैः सदा स्तूयमानं महाबाहुं वन्देहङ्गणनायकं सृष्टिगणपति प्रतन्नमामि चतुराननवन्द्यमानं ఇచ్చానుకూలమిలం దానం తంతుందిరసూత్రం పుత్రం విలాసచతురం శివయ శివాయ ఉదండ ప్రతస్మరామి గణనాథమనాథబంధు సిరూర పరిశోపితండమం ఉత్ విఘ్న చండదండ అఖండలాదిర నాయక బృందవంజం డుండు గణపతి అక్షమాకుఠారం రత్న పాత్రస్వదంతకం దతైకరైర్విఘ్నరాజో డుండి నామా మదేస్తు న్విముఖగణపతి స్వదంత పాచాంకుశరత్న పాత్రం కరైర్దానోహరినీలగాత్రత్నాశుకోత్నకిరీటమాళి भौत्रय सदा मे जिमको गणेशः त्रिमुक गणपती श्री मत्त्य क्षणसिकाम् कुसाक्षवरदान दक्छेददानंकरे दा पासां चामृतपूर्णकुंभमयम् वामे तदनोमुदा दा पीटे स्वर्णमया रविंदा विलस विलस कन्निका बासुरे स्वासीन त्रिमुक

महोदरित ख्या तो ज्ञानब्रह्म प्रकाशक मोहासुर निहंता वै आकुवाहन चुवनगणपति विश्व विश्वसृष्टिक नमो नमस्ते सच्चा सच्चा शुंडि धूम्रवर्णगणपति धूम्रवर्णवताचाभिमासुरनाशक आकुवाहन एवास స్వాత్మేతి స శ్వేతార్క గణపతి డెబ్భై మూడు ఓం నమో గణపతే శ్వేతార్క నివాసాయ వాసుదేవ ప్రియాయ దక్ష ప్రజాపతి రక్షకాయ సూర్యవరదాయ కుమారగురవే డెబ్బది నాలుగు ఆధార గణపతి దీంతో సంపూర్ణం నాదం బాలసాను సదృశం

ವಿಾಯಕ ಪದಾರಣಮಸ್ತು ಗಣೇಶ ಪದಾರ ವಿರ್ಪಣಮಸ್ತು ಸರ್ವೇ ಜನ ಸುಖನೂ ಬವ